श्रीमन्नारायणीयम् अथ तृतीयस्कन्धः नवमं दशकम् ब्रह्मणस्तप भुवननिर्मितिश्च स्थितस्य कमलोद्भव स्तवहिनाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् कयेष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नाळरन्ध्राध्वना स्वयोगबलवीद्यया समवरूढवान् प्रौढधी त्वदीयमतिमोहनं न तु कळेवरं दृष्टवान् ततः स खलु नालिका विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर् दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधी भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत् कटकहारकेयूरयुक् मणिस्फुरितमेकलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तनयि भावये कमलजन्मनिदर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशो कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णिता स्वगुणब्रह्मि मा पाहि माम् लभस्व भुवनत्रयी रचनदक्षतामक्षता गृहाण मदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधने मयि च भक्तिरत्युत्कटे उदीर्य गिरमादधान् उदितचेतसंवेधसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपातसी पीतवान् तवैव कृपया पुनः
सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयी प्रववृते प्रजानिर्मितौ तथाविधकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि माम् गुरुदयोक्षितैरीक्षितैः श्रीहरये नमः। सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द।